अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। श्रीलङ्कादेशस्य राष्ट्रपतिपदग्रहणानन्तरं स्वीय प्रथमक्रमिकभारतयात्रायाम् अस्ति अनुराग कुमार दिसानायके इत्यसौ। अद्य प्रधानमन्त्री नरेन्द्र मोदिनं मिलित्वा कुर्यात् द्विपक्षस्तरीयवार्ताम्। उभौ देशौ अन्तरा स्यात् महत्त्वपूर्णं सन्धिपत्र हस्ताक्षरणम्। अद्य प्रभृति राज्यसभायां समारब्धा भवेत् संविधानपरा विशेष चर्चा। शासनपक्षतः निर्मला सीतारामन्, JP नड्डा इत्येतौ समेत्य अन्य सदस्याः, विपक्षतः मल्लिकार्जुन खड़गे अथ अन्ये च उपस्थापयेयुः स्वमन्तव्यादिकम्। छत्तीसगढ़ राज्ये नक्सलवादिनां मुख्यस्थले उपस्थितः भवेत् गृहमन्त्री अमित शाहः। अद्य नक्सलवादिनाम् आक्रमणजाते हतानां यूनां परिजनैः सह कुर्यादसौ संवादम्। सुरक्षाविषये समीक्षोपवेशनमपि तत्र अनुष्ठितं भवेत्। सीरिया देशे नवीन शासकाश्वासनात् परं जीवनं प्रत्यावर्तते सुपथे। पुनः उद्घटिताः तत्र विद्यालयाः। ख्रीष्ट समुदायः अपि नियमितासु रविवासरीय सेवासु भागं गृहीतवान्। अथ भारतस्य महिला हॉकी दलस्य विजयः। एतेन चीनदेशीय दलं पराजित्य सततं द्विवारं कनिष्ठवर्गीयायाम् एशिया कप इत्याभिधीय प्रतियोगितायाम् आप्तः विजयः। साम्प्रतं वार्ताः विस्तृतीकृताः। श्रीलङ्कादेशस्य राष्ट्रपतिपदग्रहणानन्तरं स्वीय प्रथमक्रमिकभारतयात्रायाम् अनुराग कुमार दिसानायके इत्यसौ अस्ति। अद्य प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिल्य द्विपक्षस्तरीयवार्तामपि असौ कुर्यात्। उभौ देशौ अन्तरा तावत् महत्त्वपूर्णसन्धिपत्र हस्ताक्षरणमपि भवेत् इति अवधातव्यम्। संसदः शीतकालिकसत्रं प्रवर्तमानमस्ति। अद्य प्रभृति राज्यसभायां भारतस्य संविधानस्य 75 गौरवपूर्णयात्रायाः चर्चायाः आरम्भः स्यात्। उच्चसदने एषा चर्चा द्विदिवसात्मिकी अस्ति। अनेन सहैव राज्यसभायां स्थायीसमितिसम्बद्धानि अनेकानि प्रतिवेदनानि विवरणानि च प्रकाशितानि भवेयुः। प्रधानमन्त्री नरेन्द्र मोदी रविवासरे दिल्ल्यां मुख्यसचिवानां चतुर्थस्य राष्ट्रीयसम्मेलनस्य अध्यक्षतां कृतवान्। त्रिदिवसीय सम्मेलनस्य समापनावसरे असौ उक्तवान् यत् जनकल्याणं सुशासनं च अस्माकं कार्यस्य मूले स्तः, यन्माध्यमेन वयं विकसितभारतस्य लक्ष्यं प्राप्तुं शक्नुमः। तेन राज्येभ्यः तेषां प्रावधानानां सरलीकरणाय उक्तं, यानि प्रायः नागरिकोत्पीडनस्य कारणस्वरूपाणि जायन्ते। प्रधानमन्त्री प्राचीनपाण्डुलिपीनां महत्त्वं तासां च अन्तर्जालोपस्थापनार्थं च प्रौद्योगिक्याः उपयोगविषये अपि सबलम् उक्तवान्। महाराष्ट्रस्य नागपुरे रविवासरे देवेन्द्र फडणवीसस्य मन्त्रिमण्डलस्य विस्तारः जातः। राज्ये फडणवीस प्रशासने 33 केन्द्रीयमन्त्रिणः, 6 राज्यमन्त्रिणः च शपथवचांसि स्वीकृतवन्तः। नागपुरस्थिते राजभवने महाराष्ट्रस्य राज्यपालः CP राधाकृष्णन् इत्यसौ नवमन्त्रिभ्यः पदस्य गोपनीयतायाः च शपथवचनानि अदापयत्। केन्द्रीय गृहमन्त्री अमित शाहः हिंसामार्गात् समाजस्य मुख्यपटलं प्रति नक्सलवादिभिः छत्तीसगढ़स्य जगदलपुरे संवादं कृतवान्। गृहमन्त्री अस्त्राणि परित्यक्तवतां पुनर्वासाय विहितप्रयासान् अगणयत्। अमित शाहः उक्तवान् यत् एतद्विषये भद्रतरनीतिः शीघ्रमेव समस्तराज्यैः सह प्रकाशिता भवेत् इति। अद्य नक्सलाक्रमणे हतानां यूनां परिजनैः सह संवादमपि असौ साधयेत्। सुरक्षाविषये अपि तत्र समीक्षोपवेशनं भवेत्। जो लोग हाथ में हथियार पकड़े उनको मेन स्ट्रीम में, मुख्य धारा में वापस लाना। इसलिए मैंने छत्तीसगढ़ के गृह मंत्री जी को कहा था कि अब जहां जहां सरेंडर हुआ है वह सब राज्य में जाकर एक सबसे अच्छी पॉलिसी छत्तीसगढ़ की बनाए, जिसको हम पूरे देश भर में रिप्लिका कर सरेंडर हथियारी
युवाओं को पुनः प्रस्थापित समाज में करने का एक नया पॉलिसी बनाएंगे और कुछ ही दिनों में पॉलिसी भी अच्छे तरीके से तैयार होकर सभी राज्यों को हम भेजेंगे और इसके आधार पर भले 10 साल पहले समर्पण किया है उसके जीवन को संवारने के लिए, इसके परिवार को मजबूत करने के लिए, आर्थिक रूप से उसको मजबूत करने के लिए भारत सरकार काम करेगी। बहुजन समाज पार्टी इत्येतद्दलम् एकं राष्ट्रम् एकं निर्वाचनम् इत्येतस्य विचारविशेषस्य समर्थनं विहितवत्। एतस्य दलस्य प्रमुखपदासीना मायावती वार्ताहरान् सम्बोध्य निरूपितवती यत् दलगतां कुत्सितां राजनीतिं न विधाय एतस्य विचारविशेषस्य समर्थनं कर्तव्यं, यतः उपक्रमः एषः राष्ट्रहितपरः अस्ति इति। सम्भल जनपदे प्रायः 46 वर्षाणि यावत् पिहिते भगवतः शिवस्य मन्दिरे ह्यः प्रातः पूजनादिकम् आरब्धम्। जनैः भक्तिभावेन श्रीगणेशस्य, भगवतः शिवशङ्करस्य, श्रीहनुमतः च नीराजनादिकं सश्रद्धं विहितम्। नखासा स्थिते आरक्षिक्षेत्रे प्रायः 50 वर्षाणि यावत् पिहितस्य भगवतः शिवस्य मन्दिरस्य द्वाराणि प्रशासनम् उद्घाटयत्। वस्तुतः अवैधाधिक्रमणस्य, विद्युच्चौर्यस्य च विरुद्धं जनपदाधिकारिणः, आरक्षिप्रमुखस्य च दलयोः सहसान्वीक्षणक्रमे एतत् मन्दिरं प्रकाशमागतम्। मन्दिरस्य पार्श्वस्थः कूपः पट्टिकाभिः पूरितः आसीत्। एवम् अन्ततः 8सप्तत्यधिकैकोनविंशतिशततमाब्दात् पश्चात् पिहितं मन्दिरमेतत् अधुना आरक्षिभिः उद्घाटितम् इति अवधेयास्पदम्। हॉकी क्रीडायाः राष्ट्रान्तरीयस्पर्धाः साम्प्रतं देशस्य प्रतिगृहं दृष्टाः किं वा दर्शिताः भवेयुः। वस्तुतः भारतस्य राष्ट्रीयप्रसारणवाहिन्या दूरदर्शनेन ऐतिहासिकः निर्णयः विहितः। यदि अनुसारेण हॉकी इण्डिया लीग् इत्येतया संस्थया सह आधिकारिकप्रसारणसहभागिताम् आश्रित्य सहमतिपत्रं हस्ताक्षरितमस्ति। अचिरादेव प्रसारभारत्याः अध्यक्षस्य नवनीतसहगलस्य अथ हॉकी इण्डिया लीग् इत्येतस्याः संस्थायाः सञ्चालनसमितिसदस्यस्य भोलानाथसिंहस्य च मध्ये एतत् सहमतिसम्बद्धं पत्रं हस्ताक्षरितं जातम्। एवं डिसेम्बर् मासस्य 28 दिनाङ्कतः आरप्स्यमानायाः हॉकी इण्डिया लीग् इत्येतत् सम्बद्धायाः प्रतियोगितायाः जीवत्प्रसारणं डीडी स्पोर्ट्स् इत्यत्र अथ प्रसारभारत्याः एव अध्यन्तर्जालपरे मञ्चे अपि द्रष्टुं शक्येत। अत्रावसरे प्रसारभारत्याः अध्यक्षः नवनीतसहगलः उक्तवान्, दूरदर्शने हॉकी इण्डिया इत्येतत् सम्बद्धानां विविधप्रतियोगितानां जीवत्प्रसारणसौविध्यकारणात् हॉकी क्रीडा देशस्य प्रतिकोणं यावत् सुलभायिता स्यात् इति। नौसेना प्रमुखः एडमिरल दिनेश के त्रिपाठी इत्यसौ चतुर्दिवसीय यात्रामुद्दिश्य इंडोनेशिया देशे अस्ति। एतस्य यात्राविशेषस्य उद्देश्यं द्वयोः देशयोः मध्ये सामुद्रिकक्षेत्रसहितेषु अनेकव्यापकविषयेषु इतोपि गतिसंवर्धनमस्ति। एतदर्थं नौसेना प्रमुखः इंडोनेशिया देशस्य रक्षामन्त्रिणं, सैन्याधिपतिं, नौसेना प्रमुखं च सम्मिल्य संवादक्रममपि विशिष्टं साधयेत्। भारतेन जमैकादेशाय प्रायः 60 टन परिमितापत्कालिकानां चिकित्सा संसाधनानां, विद्युदुत्पादकयन्त्राणाम् अथ अन्योपयोगि साधनानां च नूतनं साहाय्यशाकल्यं प्रेषितं, यत् देशस्य स्वास्थ्यसेवायाः आवश्यकताप्रपूरणे सहायकं सेत्स्यति। तेषाम् आपद्गतां सज्जतां च वर्धयिष्यति। एषा सहायता जमैकादेशस्य स्वास्थ्यसेवायाः आवश्यकतानां, चिकित्सासंरचनानां च पुनर्वासेन सहैव चक्रवातं विरुध्य आपदः सज्जतां सुदृढां करिष्यति। भारतेन पैगोडा इत्याभिधेय बौद्धपूजनस्थलानि नवीनीकृत्य म्यान्मारदेशाय समर्पितानि। एतस्मिन् अवसरे म्यान्मारदेशे भारतस्य राजदूतः अभय ठाकुरः, म्यान्मारदेशस्य धार्मिक सांस्कृतिक प्रकरणमन्त्री यू टेन ऊ ल्विन् इत्यसौ च उपस्थितौ आस्ताम्। म्यान्मारदेशे बहुसंख्याकाः भारतीयनागरिकाः आजीविकावञ्चनाधारेण मानवतस्करपरस्य कुकृत्यस्य निकषे पतन्ति। ते च एतदेव आलक्ष्य थाईलैंड, मलेशिया, सिंगापुर सदृशेषु देशेषु प्रेषिताः जायन्ते। एतामेव समस्यां ध्यात्वा भारतीयदूतावासेन स्वीयविज्ञप्त्यां प्रकाशितं यत् भारतीयनागरिकाः विश्वासघातपूर्णेभ्यः दूरभाषवचनेभ्यः आत्मानं परिहरन्तु। यदा कदापि एवंविधं किमपि आह्वानं भवेत् तदा प्रथमं म्यान्मारदेशस्थितेन भारतीयदूतावासेन सह सम्पर्कं कुर्वन्तु इति।
भारते 17,200-तमाब्दतः 23,200-तमाब्दं यावत् मलेरिया इत्यस्य विशेषज्वररोगस्य प्रकरणेषु अथ तत्सम्बद्धे मृत्युजाते च प्रतिशतम् 69 नैयून्यम् अंकितमस्ति। विश्वस्वास्थ्यसङ्घटनपक्षतः प्रकाशितस्य नवीनतमप्रतिवेदनस्य अनुसारेण भारतेन मलेरिया सम्बद्धप्रकरणेषु अपचितिम् आधृत्य महत्त्वपूर्णप्रगतिः कृता अस्ति। एतत् प्रतिवेदनानुसारेण मलेरिया इत्येतेन विशेषज्वरेण ग्रस्तानां रोगिणां संख्या 17,200-तमे अब्दे प्रायः 64,00,000 आसीत्, या हि 23,200-तमे वर्षे न्यूनीभूय 20,00,000 अंकितं गता अस्ति। तावत् भारत ऑस्ट्रेलिया देशयोः मध्ये जायमानायाः क्रिकेट क्रीडायाः तृतीयनिकषस्पर्धायां ह्यः द्वितीयदिवसस्य अवसानकाले ऑस्ट्रेलिया देशेन स्वीये प्रथमपर्याये 7 स्तूभानि पुरस्सरं 5,164 धावनाङ्काः समर्जिताः। ऑस्ट्रेलिया दलपक्षतः ट्रेविस हेड, स्टीवन स्मिथ इत्येतौ शताधिकाङ्कान् अर्जितवन्तौ। जसप्रीत बुमराह इत्यसौ ह्यः ऑस्ट्रेलिया दलीयान् 5 क्रीडकान् बहिष्कृतवान्। साम्प्रतं तृतीयनिकषस्पर्धायाः तृतीयदिवसस्य आरम्भः अपि जातः, यत्र 8 क्रीडकाः बहिष्कृताः जाताः सन्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।